प्रणं यशिरसा देवं गौरीपुत्रं विनायकं भक्तावासां स्मरेन्नित्यम् आयुष्कामार्थसिद्धये वक्रतुण्डमहाकायसूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा प्रथमं वक्रतुण्डञ्च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं फालचन्द्रञ्च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्याः सर्वसिद्धिकरं भवेत् ॐ श्रीगणेशाय नमः